भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा
इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः
तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द
मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा
भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा
इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः
तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम्
मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा
भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा
इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः
तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र
स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा
भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाचल् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा
इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणा इति स्तोतुम् वाचल् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा మా వీడియో మీకు నచ్చినట్లయితే కిందనున్న సబ్స్క్రైబ్ బటన్ ని క్లిక్ చేసి పక్కనే ఉన్న గంట సింబల్ నొక్కండి.